ಮಾರ್ಗಶಿರ ಮಾಸದ ಪ್ರತಿಯೊಂದು ದಿನವೂ ವಿಶೇಷವಾದದ್ದು ಈ ಮಾರ್ಗಶಿರ ಮಾಸದ ಬುಧವಾರ ಈ ದಿನ ನಾವು ಸರ್ವ ವಿಘ್ನಹರ ಗಣೇಶ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವು ನಾವು ಯೋಚಿಸಿದ್ದಕ್ಕಿಂತ ಹೆಚ್ಚು ಫಲವನ್ನು ಕೊಡುತ್ತದೆ ಸರ್ವ ವಿಘ್ನಹರ ಗಣೇಶನ ಮಂತ್ರವು ಸರ್ವ ವಿಘ್ನವನ್ನು ನಾಶ ಮಾಡುತ್ತದೆ ಸರ್ವ ಸರ್ವಸಿದ್ಧಿಯನ್ನೂ ಕೊಡುತ್ತದೆ कार्यसिद्धि इष्टार्ध सिद्धि धन अभिवृद्धि नाकत्त्वद गुण बर्गशिर बुधव भक्ति के एकदन्तमहाकाय लम्बोधर विघ्ननाशकर ेरं वा प्रण ॐ श्री सिद्धिनायकनमो नमः एकदन्तमहाकायं लम्बोधरखजाननं विघ्ननाशकरं देव हेरं b a देवं हेरं वा प्रणमाम्यहम् ॐ श्रीसिद्धिविनायक नमो नमः एकदन्तमहाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हेरं वा देवं हेरं वा प्रणमाम्यहम् ॐ नमो नमः एकदन्तं महाकायं लम्बोदरकजाननं विघ्ननाशकरं देवं हेरं वा

दन्तमहाकायं लम्बोदरकजानन विघ्ननाशकरं देवं हैरं प्रणमाम्यहम् ॐ श्रीसिद्धिविनायक नमो नमः एकदन्तमहाकायं लम्बोदरगजाननम् विघ्ननाशकरं देवं हेरं वा प्रणमाम्यहम् ॐ श्रीसिद्धिविनायकनमो नमः एकदन्तमहाकायं लम्बोदरकजाननं विघ्ननाशकरं देवं हेरं वा महाकायं लम्बोदरकजाननं विघ्ननाशकरं देवं हेरम्बा प्रणमाम्यहम् ॐ श्रीसिद्धिविनायक नमो नमः एकदन्तमहाकायं लम्बो ेवं एलम्बा प्रणमाम्य ॐ नमो नमः एकदन्तमहाकायं लम्बोदर विघ्ननाशकरं केकगन्तमहाकाय लम्बोदगजानन् विघ्ननाशकरं दे देवं हेरं वा प्रणमाम्यहं ॐ श्रीसिद्धिनायकनमो नमः एकदन्तमहाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हेरं वा ॐ नमः एकदन्तमहाकायं लम्बोदरप्रजाननं विघ्ननाशकरेवं देवं वा प्रणमाम्यहं ॐ नमो नमः एकदन्तमहाकायं लम्बो शकरं देवं हेरम्बा प्रणमाम्यहम् ॐ श्रीसिद्धिविनायक नमो नमः एकदन्तमहाकायं लम्बोदर गजा